श्रीकृष्णप्रेमी महाप्रभु विरचितायां वैष्णवसंहितायां तुलसीदासचरित्रात् एका घटना। आसीत् तुलसीदासः नाम सर्वशास्त्रार्थपण्डितः, राघवध्यानतत्परः महात्मा च। सः काश्यां भागीरथीनदीतीरे विपुलं मठं निर्माय अन्वहं सत्सङ्गं करोति स्म। राम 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 राम। दिने दिने साधवः तत्रैव वासं कृत्वा अखण्डरामनाम तारकमन्त्रजपं कुर्वन्ति स्म। बहवः धर्मज्ञाः श्रद्धावन्तः धनिकाः अन्नदानाय धनं धान्यं च तन्मठे प्रयच्छन्ति स्म। विरक्तः तुलसीदासः निर्ममः निर्भरः सन् राघवस्य कृपां पश्यन् तन्नामकीर्तनमेव करोति स्म। कदाचित् तस्करः कश्चिदागत्य ईदृशं मठं धनधान्यसमृद्धं दृष्ट्वा सः खलः स्पृहाम् अलभत। अर्धरात्रौ स पापात्मा यदा नामसङ्कीर्तनं प्रवर्तते स्म तदा क्षिप्रमेव धनं धान्यं हृत्वा बहिर्द्वारं प्रति अधावत्। तदा तत्रैव तिष्ठन्तौ सायुधौ द्वारपालकौ दृष्ट्वा चिन्ताकुलः आसीत्। भीतसमाकुलः चोरः पुनः पुनः समागत्य तौ दृष्ट्वा बहिः गन्तुं न अशक्नोत्। तावत् कृपासिन्धुः तुलसीदासः नामकीर्तनम् आचरन् आगच्छत्। तं तुलसीदासं दृष्ट्वा भीतः सद्य एव शिरसा प्रणम्य दीनः तस्करः कृताञ्जलिः अवदत्। भगवन्, पापबुद्धिसमन्वितोऽहं धनलाभेन तावकं धनम् आदाय गृहं यदा सत्वरं गच्छामि स्म तदा महावीरौ द्वारपालकौ खड्गधारिणौ दृष्ट्वा अत्र भीतः तिष्ठामि। मां क्षमस्व कृपानिधे। तदा दीनवत्सलः तुलसीदासः तस्करम् अवदत्, भवान् हि वैष्णवश्रेष्ठः, त्वयि रामः प्रसीदति, त्वया हि श्रुतिवाचामगोचरः भगवान् दृष्टः। अस्मिन् मठे न क्वापि द्वारपालकौ मया नियुक्तौ, नूनं तौ महात्मानौ साक्षात् श्रीरामलक्ष्मणौ एव। त्वं दारिद्र्यात् दुःखितोऽसि, तस्मादेव चौर्यं करोषि। त्वं यथेष्टं धनं स्वीकुरु, अहं सदा त्वयि प्रसन्नोऽस्मि। इदं धनं न मामकं, रामस्यैव इति तत्र न संशयः। श्रियः पतिः जगन्नाथः राघवः आवयोः पिता, तस्मात् किञ्चिदपि तव पापं न। चिन्तां भयं च सन्त्यज, पित्रार्जितं धनं सर्वं तनयेन एव लब्धव्यं किल। भवान् तु भागवतश्रेष्ठः, कामक्रोधविवर्जितः अस्ति। चोरं मां भ्रातृवत् प्रेम्णा पश्यति। ब्राह्मणोत्तमा, तवैव दर्शनात् अद्य नवजीवनं प्राप्तः अस्मि। किम् अनेन धनेन? कृपया मह्यं रामनामधनं देहि। इत्युक्त्वा विहिताञ्जलिः तस्करः तुलसीदासपादयोः निपत्य प्रेमभावेन अरोदत्। तदा महामनः तुलसीदासः तस्यैव शिरसि स्वकरपङ्कजं निधाय तस्य कर्णे तारकमन्त्रम् उपदिशत्। तदा प्रभृति चोरः अपि वैष्णवत्वम् अवाप्य तत्रैव नित्यं प्रेम्णा कैङ्कर्यमाचरन् न्यवसत्।
एवं वैष्णवाः स्वार्जितेषु धनेषु कदापि ममतां न कुर्वन्ति। अमलमानसाः भागवतोत्तमाः अत्यन्तदुष्टमपि प्रेम्णा एव समुद्धृत्य अभिरक्षन्ति। पापबुद्ध्यापि ये सङ्गं कुर्वन्ति हि महात्मना आत्मशुद्धिं प्राप्नुवन्ति तत्क्षणादेव ते कला।